यथा यागमस्य प्रवक्ष्यामि इत्युद्दिश्य यागगृहगुप्तिं रुद्रशक्तिसमावेशशाली व्याप्तिज्ञगुरु सतत्वं पराशक्तिवीर्य सारदां च मन्त्रादिस्थावरान्तरस्य विश्वस्य उक्त्वा उद्दिष्ट भगवत् जननाश्रयभूतम् आपदौ यतिचोत्पन्ना पूर्वोक्तं यागमारभेत भावी चतुर्द्वारादि विभागं पूर्वोद्दिष्टरूपं मण्डलं भगवत्पूजार्थमारभेत। तत्र श्रेयांसि बहुविघ्नानि इति नयं स्वीकृत्य श्रेयांसि बहुविघ्नानि तत्र विघ्नानि समायान्ति आपत् इति रूपेण विघ्नानि उपतिष्ठन्ति यदि चोत्पन्ना पूर्वोक्तं यागमारभेत। पुरा यत् याग तत् त्रिविधं यागं प्रोक्तं न वा? आपदानां प्रशमार्थम् आसीत् किं सूक्ष्मयागः, स्थूलयागः, योग इत्यादीनां प्रशमनार्थं, व्याधि इत्यादीनां प्रशमनार्थम् आसीत् सूक्ष्मयागः, और ज्ञानस्य सिद्ध्यर्थं शिवैक नेत्र भगवान नेत्रनाथस्य तादात्म्यं, नेत्रनाथस्य भावं प्राप्तुम् आसीत् परयागः। यदि आपदि उत्पन्नाः पूर्वोक्तं यागमारभेत आपदादीनां प्रशमनार्थं स्थूलयाग इति यत् सर्व श्वेतोपचारैः इत्यादिवत् यत् पुरा मण्डलादिकं निर्माय यादृशं यजनं प्रोक्तम् आसीत् तम् आरभेत। भाविचतुर्द्वारादि विभागं पूर्वोदिष्टरूपं चतुर्ये पूर्वादिदिक्षु और परा दिक्षु देवतानाम् इंद्रादि दिक्पालानाम् अष्ट किमासीत् ब्राह्म्यादि देवीनां तत्र अष्टमा या देवी भवति अस्माकं क्रमे या महालक्ष्मी उच्यते सा काश्मीरकानां मते सा एव बहुरूपा इति पदेन निर्दिष्टा। तो दिक्षु विदिक्षु अष्टदेवतानां तासां च भैरवादीनां एवं विधाः भगवत्पूजार्थम् आरभेत। मण्डलं निर्माय साध्यं विमृश्य तद्द्रव्यं संभारेण तु संभृतं रजश्चन्दन कुंकुम धूपादि सामग्री साध्यं श्रेयो विसन्धिना विमृश्य श्रीमदमृतेश पूजा होमाद्यात्मना यागस्तु क्रियते यस्य साध्यस्य कस्यचित् तस्य शान्तिः प्रजायते आपदो नश्यन्ति। आत्मनः कृते वा कुर्यात् परेषां कृते वा कुर्यात् तत्सर्वं यथा यज्ञसंभारादीन् उपस्करणानि संभृत्य आदाय परिगृह्य तो साध्यं विमृश्य तद्द्रव्यं साध्यम् अर्थात यत्किमपि साधनीयं स्यात्। साध्यः तत्र पुरा बहुवारम् आगतः। मंत्रजित नेत्र बीजस्य मध्ये साध्यं सम्पुटी साध्य नामाक्षरं साध्य नाम दत्वा तदनन्तरं यागम् आरभेत्। तेन यागेन यतो हि सूक्ष्म स्थूल यागेन आपदाः नश्यन्ति, तो अनेन आपदाः आत्मनः आपदाः नश्यन्ति, परेषां वा यस्य निमित्तं यागादिकं क्रियते तस्यापि नश्यन्ति, तस्य शान्तिः प्रजायते आपदो नश्यन्ति। तिलं क्षीरं घृतेनैव सितशर्करया सह होमयेद् यस्य नाम्ना स साध्यः शान्तिमवाप्नुयात्। यस्य नाम्ना तत्र पूर्वमेव नाम ग्रहण आदि यथा संकल्प एव भवति। वैदिकेषु यथा क्रियते अमुक नाम गोत्रोत्पन्नस्य यजमानस्य आयुरारोग्य ऐश्वर्यादि विवृद्ध्यर्थम अमुक नाम ब्राह्मणाः अमुक गोत्रोत्पन्नाः देशकालौ संकीर्त्य और भगवतः मृत्युंजय भट्टारकस्य प्रीत्यर्थम होमादिकं करिष्यामः। तद्वत् इहापि यस्य नाम्ना तत्र पूर्वमेव साध्यः नाम किं नाम साध्यः यस्य नाम्ना होमः क्रियते। क्षीरवृक्षसमितिभिस्तु क्षीराक्ताभिः समाहिताः होमयेद् यस्य नाम्ना च तस्य शान्तिर्भवेत् ध्रुवम्। पूजानन्तरं हिमेन मन्त्राजं यतो जपो होमस्तर्पणं च मार्जनं विप्रबोधनं। जपः पूर्वमेव प्रोक्तं, होमः इदानीं वक्ष्यमाणं। तत्र वैदिकेषु विकल्पः नास्ति।
किमुचि दिवाकरमहाभाग जी जी स्वामी। वेदे विकल्पः नास्ति। यदि ते वृथा ये अस्य नाम भवति, ये अविरक्ताः कौतूहलिनः प्रव्रजन्ति, मधुसूदन सरस्वती स्वामिना प्रोक्तं कौतूहला ते तेषां कर्मसु अधिकारः नावशिष्टः, ज्ञाने तेषां कर्मसु अधिकारः नावशिष्टः, ज्ञाने योग्यता नास्ति, अतः ते अन्तराले दन्द्रप्यमानः। ते न सिद्धः न च वा मुक्तः केवलं दुःखभागसौ। तद्वदागमे नास्ति नियमः। आगमे यदि शक्ति पर आप्तोपदेशेन उन्मेषपूर्वकं यदि एवं तस्य व्याप्तिः जायते, विमर्श शक्तेः व्याप्तिः अनुसन्धीयते, तत्र यागादीनां प्रयोजनं नास्ति। यदि एवं न भवति, एवं तर्हि एव न भवति विक्षेप उपद्रवादि बाहुल्यात्, तो तदानीं किं करणीयं? तदानीं स्थूलहोमेऽपि इमे आचार्याः शिवाचार्याः कुलगुरवः स्थूलहोमेऽपि स्थूलहोममपि कुर्युः आपदादिनिवारणार्थम्, आत्मनः कृतेऽपि परेषां कृतेऽपि। तत्र सुमनो घृतसंयुक्ता होमयेद्यः यस्य नामता, तत्र कामनाभेदेन आज्य आहुत्यादि कामनाभेदेन द्रव्यभेदः। क्षीरवृक्षासमेद्भिः शान्तिर्भवति, होमेन मन्त्रराजं तर्पयेत्, पूजनानन्तरं पूजनं कुर्यात्, तन् जपं वा कुर्यात्, होमेन होमः कुर्यात्, तदनन्तरं मन्त्रराजस्य तर्पणम्। ओम जुं सः नेत्रनादं तर्पयामि, ओम जुं सः नेत्रनादं तर्पयामि, ओम जुं सः नेत्रनादं तर्पयामि। तत्र दशांशं कृत्वा तर्पणं कुर्यात्, तस्य शान्तिर्भवेत्, तदनन्तरं शान्तिर्भवति। सुमनो घृतसंयुक्ता, यदा तत्र यक्षानुरूपा बलिः दीयते, यादृशः यक्षः तादृशी बलिर्दीयते। ये यक्षः यदि केवलम् विमर्शेनैव प्रसन्नः जायते, तर्हि बलिरावश्यकता नास्ति। यदि उपद्रावयति, तर्हि तस्मै होमादिभिः तस्य शान्तिः करणीयम्। श्रीकामफल सुमनो घृतसंयुक्ता पुष्पादिभ्यः घृतेन संपृक्तान् पुष्पान् संयुक्तान् पुष्पान् होमयेत, तेनापि शान्तिर्भवति। श्रीकाम श्रीफलान् हुत्वा, अत्र श्री यदि लौकिक विभवस्य गोभूहिरण्य और किं भवति गोभूहिरण्य प्रासादादीनां यदि कामना वर्तते, तर्हि श्रीफलेन पुनेत। घृतगुग्गुल होमेन पुष्टिर्भवति शाश्वती, आचार्यकृतेन साध्यस्य आचार्यकृतेन होमेन साध्यस्य यस्य यः उपद्रुतः तस्य सिद्धिर्भवति। मृत्युजित संपुटं कृत्वा साध्यनाम जपेत्, यदि आत्मनो वा परस्यापि मृत्युस्तस्य न बाध्यते। साध्यस्य मंत्रेण रक्ष्यस्य आत्मनः परस्य वा इत्यर्थ, आत्मनः अपि परस्य। यथा यदि स्वयं क्रियते, ओम जुं सः मां पालय पालय, एकः आत्मनः, ओम जुं सः देवदत्तं पालय पालय, साध्यस्य मंत्रेण रक्षा भवति, परेषामपि भवति। अष्टपत्रेथ कर्मे कमले कर्णिकायां निवेशयेत्, साध्यार्नारोधितं नाम तदूर्ध्वे मृत्युजित् भवेत्। अष्टदल कमलं निर्माय तस्य साध्य नाम लिखित्वा, तत्र साध्यार्ण इति साध्य नाम प्रथमाक्षरः एव सर्वत्र गृह्यते। अत्र न जाने अनेन किम् अभिप्रेतं। तदूर्ध्वे मृत्युजित् भवेत्, स साध्यः मृत्युं तरति। अत्र मृत्युजित् भवति इत्यस्य पारमार्थिकार्थः अस्य उल्लेखः पुरा आगतः। मृत्युजित् भवेत्, मृत्युं जयति, ये अस्य तत्र प्रत्ययभेदेन मृत्युजित् भवति, मृत्युजित् अर्थात् शिवः तद्भावं प्राप्नोति। आग्नेयादि विभागेन दले श्वङ्गानि विन्यसेत्, दिरष्ट दलसम्पूर्णं बाह्ये तत्कमलं लिखेत्,
कला षोडशकेनैव पूर्वादौ पूर्वयेत्यतः 32 दलसंयुक्तं तद्बाह्ये पंकजं न्यसेत्। अब द्वितीयाधिकारो, द्वितीयाधिकारे तु अधिकं नासीत्, तत्र केवलं त्रिकोण षट्कोण इत्यादि अग्रे अष्टकोण आसीत्। अत्र आग्नेयादि विभागेन अष्टाङ्गानि दलेषु अष्टदलं निर्माय तद्विरष्टदलसं तस्य बाह्ये लिखेत षोडशदलम्, तस्य बाह्ये लिख्यते 32 दलम्। तो तत्र षोडशदले कला षोडशकेन अकारादि कलाः तत्र, और 32 दले कादिमान्तक्रमेण पूर्वादौ ईशमन्ततः पूर्वमारभ्य ईशानकोणपर्यन्तम्, अर्थात् किं किं भवति अस्य नाम सभ्येन प्रादक्षिण्यक्रमेण व्यञ्जनानि लिखेत। द्वितीयाधिकारो उक्त अन्य अग्नीश रक्षो मरुद्दिक्षु हृदयानि चत्वारि पूर्वादि दिक्चतुष्के अस्त्रं कर्णिकायां भगवदग्रे लोचनम् इति विभागः तत्कमलम् इति तस्य कमलम् इति समासः। ईशमन्ततः ये स्पष्टं जातम्। कर्णिकायां भगवदग्रे लोचनम् इति विभागः, लोचनं नेत्रं, तत्कमलं तस्य कमलं, लोचनं नेत्रनाथस्य भगवतः कमलम् इति समासः। नेत्रकमलं भगवदग्रे लोचनम् इति विभागः यद्भवति तत्र भगवतः नेत्रनाथ संबंधी कमलम्। ईशमन्ततः स्पष्टं साध्यार्णरोधिता सर्वे वर्णश्चक्रत्रये स्थिताः, चक्रत्रये दलपुञ्जत्रये साध्यार्णरोधनं प्राग् तेषां दलवर्णानां सर्वेषां मध्यतः संज्ञा साध्यस्य एव तु रोधयेत्। रोधनं साध्यार्ण सम्पुटीकृतं, साध्य मतान्तरे अर्ण नाम अक्षर एव भवति। कस्य साध्यस्य लकारेण कस्यचित् नाम भवति, तो लकारमात्रं तत्र लिखित्वा आदौ मृत्युंजय मंत्रं लिखित्वा लकारं लिखित्वा तदनन्तरं मृत्युंजय मंत्रं विलोमेन लिखित्वा तत्र संस्थापयेत्। कर्णिका मन्त्रसम्पुटमध्यगतस्य नाम्नो विशेषमाह। जीवमध्यगतं नाम कर्णिकायां निवेशयेत्। जीवगद्यं सकारान्तर्गतं नाम, सकार हकार इत्यादि अंतर्वर्ती नाम लिखेत्। षकारान्तस्थं स च काशामध्यगतम् इति अन्यत्र उक्त विधि अनुसर्तव्यः। यतोहि अत्र केवलं 32 एव कोष्टकानि भवन्ति, दलानि भवन्ति। मन्ये षकारस्य समावेशः न, संयुक्ताक्षराणां समावेशः अत्र नास्ति। बाह्ये तु पुरं चैन्द्रं वज्र भूवज्ररोधिताः। तत्सर्वादे 32 दलात्मकस्य चक्रस्य अग्रे भूवज्रं तत्र यद्भवति भूपुरं लिख्यते। एवं विधं चक्रं भूर्जपत्रे तु संलिख्य चक्रमेतद्वरानने शुद्धे निर्वृणे श्लक्ष्णे गोचरा रोजना चन्दनक्षीरयुक्तेन पश्चादेतत् पूजयन्नाचार्यः कर्पूरक्षोधं कृत्वा संवेश्य सितसूत्रेण कार्पासेन नवेन च अस्य शुद्धे निर्वृणे यस्मिन् छिद्रादिकं न सन्ति तादृशे भूर्जपत्रे लिखित्वा ईदृशं चक्रं लिखित्वा, चक्रं स्मर्यते दिवाकर महाभाग? साध्य अक्षरं लिखित्वा अष्टदलं, तस्य बाह्ये षोडशदलं, तस्य बाह्ये 32 दलं, तस्य बाह्ये ये भूपुरम और मध्ये साध्यारण संपुटितं मृत्युजित मंत्रं लिखित्वा तत् तदनन्तरं कर्पूरचूर्णादिभिः तस्य तं धूसरं कृत्वा और सितसूत्रेण श्वेतवस्त्रसूत्रेण कार्पाससूत्रेण नूतनेन कार्पाससूत्रेण तं संवेष्ट्य मधुमध्ये निधाप्येत्। मधु इत्यस्मिन् स्थापयेत्। मधु इत्यस्मिन् सुगन्धिघृतभिः सम्मिश्रिते मधु कस्मिंश्चित् पात्रे मधु दत्वा तत् यन्त्रं लिखित्वा तस्मिन् स्थापयेत्। तदनन्तरं मृदभाण्डे सन्निधाप्ये तत् पुष्पैः प्रपूजयेत्। ततः निस्सार्य मृण्मये भाण्डे
पात्रे संस्थाप्य और तस्य श्वेतपुष्पादिभिः तस्य यन्त्रस्य पूजनं कुर्यात्। पायसैर्घृतसम्मिश्रैः भक्षैर्नानाविधैस्तथा मृष्टैर्धूपैर्धूपयित्वा पूजयेत् भूरि संवृतैः। तदनन्तरं पायस घृत धूपदीप नैवेद्यादिभिः यथा यथोक्तेभ्यः षोडशादि संख्याकैः उपचारैः भूरि संवृतैः उपचारैः पूजयेत्। अस्य च अयं सन्निवेशः। बाह्येऽत्र कलशानष्टौ पूर्वादौ पूजयेत् ततः अथाग्रे पठ्यतां दिवाकरमहाभाग। अस्य च अयं सन्निवेशः। भवतां सम्यक् न आयात्, ध्वनिः न आयात्। नहीं। एकवारं एतान् सूत्रं केवी कृष्णन् महाभागः पाठे स्थातुम् इच्छन्ति न वा? बाह्ये अत्र कलशानष्टौ पूर्वादौ पूजयेत् ततः सितचन्दन कर्पूर सुधूपामोद संयुतान् रत्नगर्भाम्बु संपूर्णान् सर्वौषधि समन्वितान् सौवर्णान् राजतान् ताम्रान् मृण्मयान् वाचु शोभनान् अकालमूलान् वैकल्पिकेन मृण्मयान् जी अकालमूलान् प्रशस्तान् लक्षणान्वितान् तेषां मध्ये तु सम्पूज्य लोकपालान् क्रमेण तु अकालमूलं न कालं मूलं मधस्थानं येषां ते। अकालमूलं यस्य मूलं कदाचित् चुल्लिकोपरि संस्थाप्य कृष्णवर्णं भवति, तादृशं न स्यात्। अकालमूलं यस्य मूलं कृष्णवर्णं नास्ति तादृशं न स्यात्। अकालमूलं संपूज्य प्रणवस्वनाम नमोभिः, प्रणवस्वनाम नमोभिः तेषां शुभाज्ञा दातव्या। साध्यमुत्तमम् उत्तमम् इति वदन्नत्रत्यो विधेरनुत्तमविषयेन योज्य इति शिक्षयति। अथ प्रातर्मध्ये अन्ये सायं च निशार्धे पूजयेत् ततः यस्य नाम्ना एवं कृतम् अस्मै। यस्य नाम्ना एवं कृतम् अर्थात् यस्य नाम्ना यन्त्रादिकं लिखित्वा पूजितम् असौ सप्त व्यतिक्रान्ते एक सप्ताह पर्यन्तं त्रिशमणम् अतः चतुर्वारं प्रातःकाले, मध्याह्ने, सायाह्ने और निशीथे अर्धरात्रौ तस्य पूजनं कृत्वा यस्य नाम्ना एवं कृतं स सप्तरात्रि व्यतिक्रान्ते मृत्युजित् भवते नरः। स नरः मृत्युं जयति अर्थात् असाध्य रोगेण ग्रस्तः अपि स्वस्थः भवति। सर्वव्याधिविनिष्क्रान्तः सर्वदोषविवर्जितः, दोषः कफवातपित्तादिभिः विवर्जितः, सर्वरोगैर्विमुच्येत, ज्वरैः सर्वैर्न संशयः। अग्रे पठ्यताम्। सर्वदुःखविनिर्मुक्ता इतिः परिवर्तितः तिष्ठेत् स नरो भूयो यथा हिर्मुक्तकञ्चुकः व्याधयः उदराद्यः रोगाः पिटकाद्यः यथा हि तिष्ठेत् स नरो भूयः अर्थात् व्याधिभिः यथा स आवृतः अस्य संस्कारात् अस्य अभिषेकात् पूर्वं यथा व्याधिभिः पीडिताः आसीत् व्याधयः तं यथा सर्पाः कञ्चुकं विमुञ्चन्ति तद्वत् स व्याधिभिः आदिभिः विनिर्मुक्तः तद्वत् भवति। किञ्च किञ्च एतच्चक्रार्चायां यदि नान्यमना देवी साधकस्तत्परायणः जपहोमरतः शान्तस्तस्मिन् स्थाने तु तिष्ठति सत्त्ववान् वीर्यसम्पन्नो दयादाक्षिण्यसंयुतः
तत्रात्रे व्यतिक्रान्ते मृतांश्चैवानयेद्बलात् अत्र मृतानपि अनवहितेन अपि किंचित विक्षिप्त व्यग्रचित्तेन अपि यदि यस्य अनुष्ठानं क्रियते अस्मिन् तन्त्रोक्तं यद् अनुष्ठानं क्रियते स तु किं भवति मृत्युं जयति सप्तरात्रे व्यतिक्रान्ते सप्तरात्रे व्यतिक्रान्ते मृत्युजित् भवते नरः किन्तु अत्र यदि मृताः अपि ये मृत संजीविनी विद्या आसीत् मृताः सन् अपि अत्र तु मरणासन्नस्य स्वास्थ्यलाभः किन्तु यदि समाहितमना नान्यमना एकाग्रेण चेतसा साधकः तत्परायणः मृत्युजितनाथस्य नेत्रनाथस्य नेत्रनाथे दत्तचित्तवृत्तिः जपो होमरतः स्यात् शान्तः तस्मिन् स्थाने तु तस्मिन् स्थाने यत् तत् पुरा यत् प्रोक्तं स्थानत्रयः और किमासीत् आधार कंद मूल आधार मूल कंद हृदय कंठ लंबिका तालु और ब्रह्मरंध्र तालु आज्ञा चक्र ललाट शांत शांत नाद नाद नादांत शक्ति ही और किमासीत् व्यापिनी समना उन्मना इत्यादि स्थानेषु तस्मिन् स्थाने यदि तिष्ठति समाहितमनः नान्यमनः एकाग्रचित्तेन सप्तरात्रे व्यतिक्रान्ते मृतांश्चैवानयेत् बलात् अनुष्ठानाभ्यन्तरे कदाचित् जनाः म्रियन्ते मूर्छिता वा भवन्ति तान् अपि मृत्युमुखात् तान् आकृष्टुं समर्थः भवति यत् तत्र आगतः कालवञ्चन ये कालं वञ्चयति इति पुरा प्रोक्तं को आसीत् ये आसीत् तन्त्रसारे उन्मनी स्थाने स्थितः तस्मिन् स्थाने तु तिष्ठति तत्र उन्मनी स्थाने स्थितः योगी कालं वञ्चयति तो अत्र उन्मनी स्थाने स्थितः योगी स्वकीयं कालं वञ्चयति और साध्यस्य यस्य कृते सा यं च अनुजिघृक्षति तस्यापि कालं वञ्चयति तो कालस्य वञ्चनम् एव नाम मृतं च बलात् आनयति मृतानपि प्रत्युत जीवयेत् एवं नान्यमना एकाग्रेण चित्तेन और किंचित् व्यग्रचित्तेन जपस्य फलभेदम् एतावता प्रोक्तम् वीर्यसम्पन्नो मन्त्रवीर्यज्ञः साधकः मन्त्रसिद्ध आचार्यो एवं विधश्च गोभो हिरण्यवस्त्राद्यै इतः परं तादृशः आचार्यः कथं सत्कार्यः सेवा शुश्रूषादिभिः तस्य किमर्थम् अभ्यर्थनं करणीयम् इति अग्रे वक्ष्यते पठ्यतां गोभो हिरण्यवस्त्राद्यैः हिरण्यवस्त्राद्यै केयूरतकादिभिः बुद्ध्योऽसौ भक्त्या भक्त्या शान्तिपुष्ट्या विशेषतः यस्मान् मन्त्रमयो वै सः शिवः साक्षात् उदैशिकः तेन पूजितात्रेण सर्वे सिद्धे फलप्रदः भवन्तु कृतं भद्रे मन्त्रमयैः पूर्वोक्त्या शिवावेशमयत्वात् सर्वे इति चक्रपूजिता मन्त्रा अत्र च माया प्रमातृसुलभः संशयस्याप्य इत्यन्वयव्यतिरेकोक्तिभ्याम् आह सत्यं मे नान्वितं वचः यदि तु न गुरुवर्चा क्रियते तदा एवं भवति इत्याह अन्यथा सिद्धिहानिः स्यात् शतं चैव निरर्थकम् आचार्यापि अन्यथा सिद्धिहानिः स्यात् शतं चैव निरर्थकम् आचार्यस्यापि साध्यस्य कृत्या स्थिति विनाशिनी तो गुरुवर्चा ये अस्य सिद्ध्यर्थं सर्वादो ये वद सिद्धिदा गुरुवागैव सर्वे ग्रंथा विडम्बका गुरूणाम् अर्चना यस्य गुरोः सकाशात् इति मात्रम् अपि ज्ञायते तस्यापि अर्चना अवश्यमेव करणीया
गुरोः गुरोरर्चा अवश्यमेव करणीयम्। यः गुरोरर्चा एवं विधे गोभू हिरण्यवस्त्रादिभिः केयूरकटकादिभिः यः आचार्यम् आगमशास्त्रवेत्तारम् आचार्यं न समर्चते यस्मान् मंत्रमयो वै स शिवः साक्षात् दैशिकः। दैशिकः साक्षात् परमेश्वर एव भवति, तस्य अर्चना क्रियते। तो अर्चनां विना नारायण भवान् इदानीं क्व स्थितः? पाठ कक्षा चलति। पूजित तेन पूजित मात्रेण सर्वे सर्वसिद्धि फलप्रदा गुरोः आचार्यस्य साक्षात् शिवत्वं भवति प्रत्यक्षं शिवरूपिणम्। तो आचार्यस्य पूजनेन सर्वविधा सिद्धयः समुल्लसन्ति भवन्ति अवितथं भद्रे। किंतु यदि एवं न क्रियते, आचार्यः न संतुष्यते तर्हि मंत्रमय इति यदि तु न गुरुवार्चा क्रियते तदा एवं भवति। तदा किं भवति? अन्यथा सिद्ध्यहानिः स्यात्। कृतं चैव निरत सर्वं व्यर्थं गच्छति, कृतं व्यर्थं भवति। और यदि कदाचित् तस्य सिद्धिरपि स्यात् तत्सिद्धीनामपि हानिर्भवति, कार्यसिद्धिर्न भवति। आचार्यस्यापि साध्यस्य कृत्या स्थितिविनाशिनी। तो आचार्यस्यापि और साध्यस्यापि स्थितिविनाशिनी ये कृत्या या उत्पद्यते। आसतां समयपुत्र साधकाः आचार्यस्यापि साध्यस्य कृत्या दृष्टिस्थितिविनाशिनी राक्षसी उत्तिष्ठत्येव गुरुवर्चनात् इत्यर्थः। गुरु अनर्चनात्। गुरोः यदि गुरूणाम् अर्चना न क्रियते तर्हि कृत्या जायते। तत्र महिम्नस्तोत्रे किं वर्तते? श्रद्धा विधुरमभिचाराय हिमखा। गुरूणां प्रति श्रद्धापितः शुश्रुगोभू हिरण्यकटकरुचिकादिभिः गुरुं संतोष्य एव यः यागादौ प्रवर्तते तस्यैव सिद्धिर्भवति। गुरोः यतो हि गुरुः शिवरूपः। यदि गुरुः न संतुष्यते तर्हि शिवे तस्य शिवस्यैव रोषात् एवं भवति। यो किं वर्तते? योऽस्मान् यः अस्माकम् उपेक्षां वा अमङ्गलं वापि इच्छति तस्यावयो प्रसादेन तानि लक्षणानि तत्त्वनिष्ठस्य तत्त्वज्ञस्य आचार्यस्य अवहेलनया तानि लक्षणानि तत् तस्मात् सर्वप्रयत्नेन मंत्रविद पूजयेत् गुरुम् इत्थं हि तस्य भवन्ति गीता मंत्रा सर्वसिद्धिफलप्रदाः। गुरोः संतोषात् ते तस्य सर्वेऽपि मंत्राः सर्वसिद्धिप्रदाः भवन्ति, अन्यथा न। तत्त्वज्ञ गुरुपूजा साधयत्यभीष्टम् इति शिवम्। अत्र तत्त्वज्ञ इति पदेन तत्त्वनिष्ठः इति ज्ञातव्यम्। नो चेत् तत्त्वानि षट् तत्त्वानि भवन्ति इति मात्रं ज्ञात्वा एव तस्य स गुरुः न भवति। षट्त्रिंशत् तत्त्वात्मकस्य प्रपञ्चस्य अतीतः प्रपञ्चातीतः अहं स्वसंविदाकारतया अवस्थितः स्वप्रकाशात्मना अवस्थितः यः एवं विमृशति तस्यैव शिवः शिवत्वं। तत्त्वज्ञ गुरुपूजा साधयत्यभीष्टम् इति शिवं कर्माति दुर्घटमपि यत्समावेशतो भृशं कुर्वते गुरुमन्त्राद्याः तन्नेत्रं शाङ्करं श्रये। ये अस्य अधिकारस्य समाप्तौ अतिदुर्घटं कर्म यत्समावेशतः यस्य व्याप्त्या भृशं दुर्घटमपि कर्म कुरुते गुरुमन्त्राद्यास्तन्नेत्रं गुरुमन्त्राद्या दुर्घटं नेत्रं किं मृत्योः मृतमपि
तासीत् पुरा किं मृतमपि आनयेत्, मृतांश्चैव आनयेत् बलात्। ये दुर्घटं कर्म वर्तते न वा? मृतांश्चाप्यानयेत् बलात्। ये नान्यमना एकाग्रेण चित्तेन यत् एवम् अनुतिष्ठते स मृतमपि, ये कदाचित् एवम् अपि भवति यत् इदानीं कश्चित् आत्मनः आरोग्यकामः सपादलक्ष किं भवति, तो सपादलक्ष मृत्युंजय जपः वैदिकः तांत्रिकः मिश्रः वा मृत्युजित् मंत्रं जपति कस्यचित् आरोग्याय, स या अनुष्ठानस्य अंतराले सः म्रियते। किन्तु यदि सिद्धः तत्त्वनिष्ठः गुरोः प्रसादात् यदि नान्यमना भूत्वा त्रिषु कालेषु चतुर्षु कालेषु प्रातः मध्याह्न सायं और निशीथ काले जपन एक सप्ताहाभ्यन्तरे मृतम अपि मृताश्चैव चान् आकर्षयेत् बलात्। दुर्घटं भवति कर्माति दुर्घटमपि यत् समावेशतो भृशं कुर्वते गुरुमन्त्राद्याः तन्नेत्रं शाङ्कतं शाङ्करं नेत्रं श्रये। इति श्रीनेत्रतन्त्रे महामहेश्वराचार्य वर्य श्रीक्षेमराज विरचिता नेत्रोद्योति षोडशोऽधिकारः। विचित्र चित्र विस्फूर्जन निज ज्योति सुधाभरैः मृत्युजित् नेत्रमैशं भयापनुत्। यस्य विचित्र चित्र स्फुरन् स्व निज ज्योति सुधाभरैः यत्र विचित्र यथा प्रोक्ते यथा प्रोक्तं वैचित्र चित्रीकृतं, तो तत्र विचित्र चित्रं विस्फूर्जति विस्फूर्जयन् निज ज्योति ही स्वप्रकाशात्मना आत्मनः विमर्श संयोगात् चित्र वैचित्र विचित्रं विश्व वैचित्र्यं यह विस्फूर्जयति स मृत्युजित् भगवान् अर्थात नैत्रमीशं भयापनुत्। भयः यद् भवति भीतिः बहुविधाष्टभीतयः सन्ति, क्वचित् जिनेषु एकविंशतिभीतयः भवन्ति, अष्टाविंशभीतयः सन्ति। अत्र केवलं जन्म मृत्यु भीतिरेव भवति। जन्म मृत्यु भयं भयापनुत्, जन्म मृत्यु भयं अपहन्नुते कारुणिकत्वात् चक्रान्तराणि अपि रक्षार्थं प्रतिपादयितुं श्रीभगवानुवाच। एतावता यत् चक्रम अष्टदलात्मकं चतुर्दशदलात्मकं द्वात्रिंशद्दलात्मकं वज्रात्मकं यत् चक्रं प्रोक्तं तस्य विधानम् उक्त्वा कारुणिकत्वात् चक्रान्तराण्यपि रक्षार्थं प्रतिपादयितुं श्रीभगवान् उवाच। यस्य चक्रस्य प्रतिपादनार्थं भगवान् उवाच अथेति पूर्वाद् अधिकारोक्त प्रमेयानन्तरम् अथ इति यतो हि बहुरनुग्राह्यो जनः। तत्र बहुविधा भवन्ति स्थानात् तत्र अधिकार परिपाक तारतम्येन सर्वे केचन कस्मिंश्चित् कर्मसु अधिकृताः, केचन नाधिकृताः, केचन तन्त्रान्तरे अधिकृताः, एवं बहूनां तत्र प्रसंगात् तत्तत् अधिकारानुरूपं यत् पर्यायाः अन्येषामपि तत् कामनाभेदेन वा यन्त्राणां लेखनं सप्तदशमे ज्ञापयिष्यते। ओम अच्छा, लक्ष्मी तंत्रम बहुतां पार्श्वे नास्ति। मम पार्श्वे वर्तते स्वामीजी। अच्छा, तो किञ्चित् पठित्वा स्थापितं लक्ष्म्याः पुस्तकं वर्तते। भगवति हरिवल्लभे मनोज्ञे त्रिभुवन भूतिकरि प्रसीद मह्यम्। पद्माने पद्मिनी पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्तां मयि सन्निधत्स्व।
लक्ष्मी लक्ष्मी तंत्रम भगवान समो भगवान अत्रिः स्वभार्यायै अनुसूयायै उक्तवान्, शिक्षितवान्। तो प्रथमे अध्याये केवलं मंगलाचरणम् एव तावत् वर्तते, ग्रंथारंभ इत्यादि अनुबंध चतुष्टय इत्यादिकम्। नमो नित्यानवद्याय जगतः सर्वहेतवे ज्ञानाय निस्तरंगाय लक्ष्मीनारायणात्मने खगासनं घृणाधारम् ईदृशं सोमभूषितम् अकलंकेन्दु सूर्यादिं लक्ष्मीरूपम् उपास्महे। केवलं सर्वादौ किं भवति, लक्ष्मीनारायणाभ्यां स्तवनं क्रियते प्रथमे श्लोके, द्वितीये खगासनं गरुडासनं, तृतीयं घृणाधारं, घृणा भवति अनुकंपा, घृणा भवति दयाल दया, तस्य आधारः दयायाः अधिष्ठानं घृणाधारः ईदृशं सोमभूषितं सोमभूषितम्। अग्रे न अकलंकेन्दु सूर्याग्निं लक्ष्मीरूपम् उपास्महे। लक्ष्मीरूपम् तस्य परब्रह्मण यदा परब्रह्म नारायणः परब्रह्मरूपेण वर्णितम् आसीत् ऐर्वज्ञसंहितायां, स एव लक्ष्मीनारायणरूपेण, स एव तस्यैव महालक्ष्मी अपि तस्यैव भगवतः रूपं लक्ष्मीरूपम् उपास्महे। अकलंकेन्दु सूर्याग्नि, अत्र सोमभुज अकलंक इंदु सूर्याग्नि, तामावह जात वेदो अग्निरूपम्। आर्द्रां पुष्करणीं पुष्टिं चंद्ररूपम्, आर्द्रां पुष्करणीं यष्टिं सूर्यरूपम्। वेद वेदांत तत्त्वज्ञं सर्वार्थ सर्वशास्त्र विशारदं सर्वसिद्धांत तत्त्वज्ञं धर्माणाम् आगतागतम् आगता आगमम् इन्द्रियं निराधारं रागद्वेष वशीकृतं चतुर्दशांग योगस्थं प्रसंख्यान विद्धे स्वरभानुना भानौ तपनतां गतां निदानं तपसामाद्यं तेजोराशिमनामयम् अत्रिम्। एतावता भगवतः अत्रेयमहर्षेः गुणानां वर्णनम्। अत्रिगुणोपेतम् अत्रिवर्गस्थमव्ययम् प्रातः संध्यामुपासीनं ऋषिं हुतहुताशनं पतिव्रतानां परमां धर्मपत्नी यशस्विनी ब्रह्म विष्णुमहेशानां जननी कारणान्तरे देवैरभिष्टुता शश्वत् शान्तिः नित्या तपस्विनी विदुषी सर्वधर्मज्ञा नित्यं पतिमनुव्रता मत्युष्टवती तास्ताः विविधा कर्मसंहिता प्रणिपात पुरस्कार अनुसूया वचो ब्रवीत। तो इत्थं लक्षण वन्तं वेद वेदांत तत्त्वज्ञं वेद वेदान्तस्य तत्त्वज्ञः शास्त्राणां विशारदः सिद्धान्तानां तत्र सिद्धान्तानां नाम सौर इत्यादि सिद्धान्तानां तत्त्वं यः जानाति धर्माणाम् आगतागतम्। अत्र धर्मः इति अनेन जीवानां भूतानां वा ग्रहणं स्यात्। भूतानाम् आगतिं गतिं तत्त्वतः यः विजानाति स वाच्या भगवान्। अत्र धर्माणां जीवानाम् आगतागतम् आगतागमं जितेन्द्रियं जिताधारम् आधारं यत् अधिष्ठानं जितं येन रागद्वेषेण राग अवशीकृतं चतुर्दशांगयोगस्थम्। अत्र चतुर्दशांगयोगः भवति, यथा पातञ्जलानाम् अष्टाङ्गं भवति तद्वत् अत्र चतुर्दशांगयोगस्थं प्रसंख्यानपरायणं। प्रसंख्यानाः सांख्ययोगे विचक्षणः निरतः तादृशं भगवन्तं ऋषिम् अत्रिं विद्धे स्वरभानुना भानो पुरा तपनतां गतम्। स्वरभानुना राहुना स्वरभानुना राहु स्वरभानुना भानु पुरा तपनतां गतं निदानं तपसामाद्यम् ईदृशं समिद्धं आद्यं तपसां यत् निदानं
तेजो राशिः तेजः पुञ्जम् अनामयं यत्र दुःख आमयादि वर्जितम् अत्रिगुणोपेतं त्रिगुणातीतम् अत्रिं ऋषिं पेतम् अत्रिवर्गस्थमव्ययम्। तत्र त्रिवर्गः धर्मार्थ काम काम इति एषु न स्थितः किन्तु मोक्षे स्थितः। आत्मनः नित्य शुद्ध बुद्ध मुक्त स्वरूपे निरतः त्रिवर्गस्थम् अव्ययम्। अव्ययम् आत्मनः शाश्वतं नित्य शुद्ध बुद्ध मुक्त स्वभावं जानानः प्रातः संध्यामुपासीनं ऋषिं हुतहुतासनम्। एवं प्रातः कृत्यं समाप्य आहनिकं समाप्य अग्निहोत्रादिकं विधाय तस्य पत्नी अनसूया अत्र उपदेष्ट्रीणां गुणानां वर्णनम् अपि भङ्ग्या उल्लेखः भवति। पतिव्रता इदानीं पृष्ट्री यद्वा अध्येतुः अस्मिन् शास्त्रे कः अधिकृतः पतिव्रतानां परमा धर्मपत्नी यशस्विनी ब्रह्म विष्णु ये तेषाम् आख्यायिका पुराणे वर्तते यतेभ्यः भगवत्या अनसूयया भक्ताः सर्वे तत्र निर्वसनः भूत्वा एतान् अस्मान् भोजयेत् इति तेभ्यः प्रार्थितः। सः पातिव्रत्यबलेन ब्रह्म विष्णु इत्यादीनां ब्रह्म विष्णु महेश्वरान् बालकभावं प्रापयित्वा तान् भोजितवती। तर्हि ब्रह्म विष्णु महेशानाम् अभिजननी किन्तु कारणान्तरे दैवैरविष्टता देवैः देवानामपि वन्द्या शाश्वत शान्ति नित्या तपस्विनी विदुषी सर्वधर्मज्ञा नित्यं पतिमनुव्रता पत्युः श्रुतवती ताताः तास्ता विविधा धर्मसंहिता प्रणिपात पुरस्कारम् अनसूया वचो ब्रवीत्। तो पत्युः अत्रेः मुनेः सकाशात् सा बहुविधा धर्मसंहितां श्रुतवती। तो सा इति बहुश्रुतानाम् एव अस्मिन् शास्त्रे अधिकारः ये यत्किमपि ज्ञातव्यं तत्पूर्वमेव येन श्रुतं तस्यैव अस्मिन् तन्त्रे अधिकारः इति सूच्यते। अनसूया कथयति, हे भगवन्, हे सर्वधर्मज्ञ, मम नाथ जगत्पति, त्वत्त एव श्रुता धर्मास्ते च बहुविधात्मका ज्ञानानि च विचित्राणि फलरूपादिभेदतः। पठ्यताम् केवि कृष्णन् जी। अत्र केवलं दुरूहस्थलान् विचारयिष्यामः। अनुसूया वचो ब्रवीत्। अनुसूया, भगवन् सर्वधर्मज्ञ मम नाथ जगत्पते, त्वत्त एव श्रुता धर्मास्ते ते बहुविधात्मिकाः ज्ञानानि च विचित्राणि फलरूपादिभेदतः। एतेभ्यो भगवद्धर्मो विशिष्टो वितृतो मया, त्वया कथयता तास्ता भगवद्धर्मसंहिताः। सूचितं तत्र तत्रैव लक्ष्मीमाहात्म्यमुत्तमम्, रहस्यत्वात् अपृष्टत्वात् न त्वया प्रकटीकृतं, तदहं श्रोतुमिच्छामि लक्ष्मीमाहात्म्यमुत्तमम्। यत् स्वभावि भवता कथं न प्रकटीकृतं? रहस्यत्वात् रहस्यत्वात् अपृष्टत्वात्। द्विविधं भवति। एकस्तु भवति ब्रूयुस्निग्धाय शिष्याय गुरुः अपि गुह्यं ब्रूयात्, स्निग्धाय शिष्याय गुह्यम् अपि ब्रूयात्। तो अतिरहस्यत्वात् अस्मात् गोपनीयत्वात् मया भवता अहं न प्रोक्तं, न शिक्षितः, लक्ष्मीतन्त्रं भवता मत्कृते न ज्ञापितम्। अपृष्टत्वात् नापृष्टः कस्यचित् ब्रूयात् इत्यपि नियमः। न चान्यायेन पृच्छतः, नापृष्टः कस्यचित् ब्रूयात् न चान्यायेन पृच्छतः। यावत् प्रणिपात पुरस्सरं तद्विद्धि प्रणिपातेन सेवया इत्यादिवत् यः पृच्छति तस्मै। रहस्यत्वात् अपृष्टत्वात् न त्वया प्रकटीकृतं, तदहं श्रोतु त्वया अत्रिणा ऋषिणा, तदहं श्रोतुमिच्छामि लक्ष्मी माहात्म्यमुत्तमम्। अग्रे पठ्यताम्। टीकायामपि एवमेव प्रोक्तम्। यत् स्वभावात् विद्वान् उपसन्नाय सम्यक् प्रोवाच तां तत्ततो ब्रह्मविद्याम्। टीका भवतां टीका नास्ति। यत् स्वभावा हि सा देवी। मम पार्श्वे वर्तते, किन्तु हिंदी भाषायां वर्तते। अच्छा अच्छा। हाँ, तत्र दुरूहस्थलान् एवं हिंदी साहाय्येनपि विचारयिष्यामः। यत् स्वभावा हि सा देवी, सा महालक्ष्मी देवी।
अनेन इत्यपि सूच्यते प्रतिपाद्यं भगवत्या महालक्ष्म्याः एव माहात्म्यं उत्तमं तन्त्रे मुख्यतया वर्णितम् अस्ति। यत् प्रमाणा यदाधारा यत् स्वभावा हि सा देवी, यत् स्वरूपा यदुद्भवा, यत् प्रमाणा यदाधारा, यदुपायाथ यत्फला, तदहं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर। भवेयं कृतकृत्याहं यस्य विज्ञानयोगतः, तं मे दर्शय पन्थानं न उपसन्नास्म्यधीहि भो। इति तस्या वचः श्रुत्वा भगवान् अत्रिमब्रवीत्। स्पष्टं पंथानं ताम तं पंथानं मे दर्शय यतो हि अहम् उपसन्नास्मि मामधीः। अत्र पृष्ठत्वेन किं भवति, अत्रि अनसूयायाः अपि पृष्ठत्वेन अस्ति एव अधिकारः योषिदादि। पारमार्थिके पक्षे त्रिगुणातीतः भवति। त्रिगुणातीतः कैर्लिङ्गे स्त्रीन् गुणानेतानतीतो भवति प्रभु किमाचारः कथं चैता स्त्रीन् गुणानति वर्तते इत्यादि गीतासु यत् गुणातीतस्य लक्षणानि सन्ति तादृशः गुणातीतः तस्य किं भवति आचार्यत्वं और उपसन्नस्य शिष्यस्य। तत्र आवश्यके यत् सम्यक् शान्तस्य शास्त्रेषु शास्त्रस्य ज्ञातुः स्वधर्मनिष्ठस्य उपसन्नस्य पन्थानम् उपसन्नास्मि प्रणिपातु उपसन्नपूर्वकं तदनन्तरम् एनं लक्ष्मीतन्त्रम् अर्थात् अभिधेयं ज्ञापयेत् बोधयति। अनेन संबन्धाविधेय प्रयोजनानि अनुबन्धचतुष्टयम् अपि भङ्ग्या सूचितं भवति। अत्रिः साधु सम्बोधितोऽस्मद्य धर्मज्ञे धर्मचारिणि मया पृष्ठेन वक्तव्यम् इति नोद्घाटितं पुरा। अर्हा त्वमसि कल्याणि लक्ष्मी माहात्म्यमुत्तमं श्रोतुं श्रुतिशिरः श्रेणि हृदयस्थं सनातनं। पुरामलयशैलस्था मुलयो धर्मतत्पराः श्रुतसात्वत विज्ञान नारदाद्देव दर्शनात् अपृच्छन्ने तमेवार्थं भगवन्तं सनातनं नारदं ब्रह्मसङ्काशं भगवद्धर्मवेदिनम्। तो एनमेव प्रश्नं ऋषयः नारदं प्रति पृष्टवन्तः। ऋषयः कथयन्ति पुरापि त्वत्त एव इति एवकार सावग्रहेण अवग्रहपूर्वम् एवकारेण प्रस्थानसाङ्कर्यं माभूत्। अर्थात् आसमन्तात् यस्य सकाशात् पदवाक्यप्रमाणदर्शनादीनाम् अध्ययनं कृतं तस्यैव सकाशात् आगमस्यापि अध्ययनं विधेयम्। इहापि भगवन् त्वत्श्रुतोऽस्माभिः शुद्धो भागवतो धर्मो मोक्षैकफललक्षणः। तत्र तत्त्वार्थकथने लक्ष्मी माहात्म्यमुत्तमं सूचितं तत्र तत्रैव नापृष्टत्वात् प्रकाशितम्। इच्छामस्तदिदं श्रोतुं भवसागरतारकं पद्मिनी वैभवं सर्वं प्रज्ञापयतु नो भवान्। नता स्म शिरसा पादौ तव संसारतारकौ अधीहि भो मुने दिव्यं प्रपन्नास्त्वां चिरं वयम्। एतावता ऋषिभिः उपसन्नेभ्यः ऋषिभ्यः नारदः पृच्छते। भगवान् देवर्षिः पृच्छते। नारदः स्पष्टं वर्तते न वा? साधु सम्बोधितोऽस्मद्य मुनयः संशितौ रताः प्रसन्नः कथयाम्यद्य लक्ष्मीतन्त्रं सनातनं। यत्र सा दृश्यते देवी स्वरूपगुणवैभवैः पद्मिनी पद्मनाभस्य महिषे पद्मसंभवा। पुरा दुर्वाससः शापात् अभिभूते पुरन्दरे निस्वाध्यायवषट्कारे भ्रष्टश्रीके जगत्त्रये दरिद्रे देववर्गे च त्रिषे धर्मे निसन्दते पितामहे सुरैः सार्धं क्षीरोदारयुषि। एतस्य
उपाख्यानं भवान् जानाति एव। एकवारं पुरन्दरः इन्द्रः ऐरावतम् आरुह्य क्वचित् गच्छति स्म। मार्गे भगवान् दुर्वासा ऋषिः पादचारेण गच्छति। तेन तस्य ऐरावतस्य कुम्भोपरि एका मालिका आसीत् निर्माल्यं, तत् उत्थाप्य और दुर्वाससः मुनेः ग्रीवायां निक्षिप्तम्। तेन अतीव पूर्वमेव कोपनः स तु ऋषिः शशाप यत् त्वं तव श्री नश्यति। भ्रष्ट लक्ष्मी, लक्ष्म्या भ्रष्टाः और तस्य दुर्वाससा अभिभूते पुरंदरे निस्वाध्याय वषट्कार जगत्त्रयी हि स्वरलक्ष्मी भवति त्रैलोकी व्यापिनी। इदानीं शक्रस्य लक्ष्मी रुष्टा तर्हि संपूर्णे जगति भ्रष्टश्रीके जगत्त्रयी त्रिजगत्यां भूलोके भूर्लोके स्वरलोके सर्वविधा लक्ष्मीः नष्टा। स्वाध्यायः अवरुद्धं वषट्कारः कोऽपि न करोति। दरिद्रा देववर्गे च इन्द्रप्रमुखे सर्वेपि भ्रष्टश्रियः, तेषु भ्रष्टश्रियेषु सत्सु श्रीकेषु सत्सु सर्वत्र आहुतयः कोऽपि न प्रास्यति। स्वाध्याय वषट्कारादीनाम् अभावे सर्वे देववर्गाः दरिद्राः जाताः। कृषे धर्मे निसन्तते यज्ञादेव धर्मः। तद् यज्ञः न क्रियते तर्हि धर्मः कृशा निसन्तते। तदनन्तरं ज्ञानसन्तानं तत् धर्मः ज्ञानसन्ततिः यद्वा अस्य प्रजातन्तुः प्रजासन्ततिः सर्वम् उच्छिन्नम्। एवं पितामहे सुरैः सार्धं क्षीरोदाहरणं सर्वेपि क्व गताः? क्षीरसागरे गताः। बहुवर्षगणान् दिव्यान् स्तप्त्वा तीव्रं महत्तपः। बहुवर्षपूर्वं दिव्यवर्षसहस्रपूर्वं पर्यन्तं तत्र महत् तपः तपश्चीर्णं तैः पितामहेन सह सर्वेपि देवताः इन्द्रप्रमुखाः तत्र गताः। तदनन्तरं सम्बोधिते जगन्नाथे देवदेवे जनार्दने पितामहेन देवाय कार्ये च विनिवेदिते क्षीरोदे मथिते देवैस्तदादिष्टेन वर्त्मना पारिजाते हयश्रेष्ठे गजेन्द्रे सरसांगणे कालकूटे समुद्भूते वारुण्यामृते तथा सह चन्द्रमसा देव्याम् उत्थितायां महार्णवात् पद्मिन्यां पद्मनाभस्य वक्षस्थायाम् अनन्तरम् तैः सर्वे विनष्टाः। भगवान् विष्णुना समुद्रमन्थनम् उपदिष्टं। समुद्रे मध्यमाने ये 14 रत्नानि समुत्पन्नानि, तेषु एका भगवती लक्ष्मी। सा क्व निवसति? पद्मनाभस्य वक्षस्थले तदनन्तरं तयावलोकिते देववर्गे श्रीमुपेयुषि, तया न वीक्षिते दैत्यवर्गे च पराजिते। तो सा लक्ष्मी तया इदानीं देवतागणाः अवलोकिताः, सर्वेपि देवताः तस्या भगवत्याः दृष्टिपातमात्रेणैव श्रीसम्पन्ना जाता। असुराश्च उपेक्षिता तया। तेन ते सर्वे असुराः अनवेक्षिताः, ते सर्वे पराजिताः। प्राप्य मोदमाने पुरन्दरे बृहस्पतिरुपागम्य रहसीदं वचोब्रवीत्। बृहस्पतिरुवाच काले सम्बोधयाम्येतच्छृणुवाक्यं पुरन्दर अन्वयव्यतिरेकाभ्यां लक्ष्म्यास्ते कथिता पुरा। महत्ता नाथ तस्या मायते स्थितिः न भृश्येत तदेवेशा तव राज्य अन्वयव्यतिरेकाभ्यां लक्ष्म्याः किं प्रोक्तं? महत्ता देवतासु अन्विता और असुरेषु व्यतिरिक्ता। तद्वत् ये असुराणां देवर्षीणाम् अवहेलकाः अपकर्तारः तेषु व्यतिरिक्ता, येषाम् अर्चकाः अनुकूलाः ये केचन सन्ति तेषु अन्विता। एवं अन्वयव्यतिरेकाभ्यां लक्ष्म्याः अन्वयव्यतिरेकाभ्यां ते महत्ता, मया तेषां महत्ता कथिता। किमर्थं कथितं? यतो हि ते पुनः यथा पुरा तव राज्य त्वं भ्रष्टश्री
दुर्वाससा शापात् तत् पुनः एवं मा न भवति। भवति। ये अन्वय व्यतिरेकाभ्यां भवान् शिक्षितः। तदा यतस्वदेवेश शरणं गच्छ पद्मिनीम्, एषा हि श्रेयसो मूलमेषा हि परमा गतिः। श्रुतीनामपि सन्धिश्च सैव देवी सनातनी, एषैव जगतां प्राणा एषैव जगतां क्रिया, एषैव जगतामिच्छा अनमेषा परावरा, एषैव सृजते काले सैषा पाति जगत्त्रयम्, जगत्संहरते चान्ते तत्तत्कारणसंस्थिता, मातरं जगतामपि जगदाम् आराध्य महत्कुतः आराध्य महत्कुतः। अनाराध्य। हम्म, ईदृशी ये सर्वेषां श्रुतिभिः और सर्वेभ्यः येषां जगतां प्राण, जगतां प्राण प्राणरूपेण संस्थितः। यं वै श्वसन्तमनुजातय उत्श्वसन्ति, प्राणरूप एते एषैव जगतां क्रिया। यत् जगतः क्रियाशक्तिरूपेण, प्राणशक्तिरूपेण, इच्छाशक्तिरूपेण, ज्ञानशक्तिरूपेण, पररूपेण अपररूपेण एषा एव सृजते काले सैव पाति जगत्त्रयम्। महालक्ष्मी एव जगज्जन्मादि हेतुः। सा एव अनुगृह्णाति, जगतां संहारं करोति। जगत्याः तत्तत् कारण संस्थिता और कारणेपि महालक्ष्मी एव स्थिता। तो मातरं जगताम् एनां जगतां मातरम् अनाराध्य महत्त्वं न क्वापि। तन्मः इत्युपासीत, तन्मह इत्युपासीत, तन्नमः इत्युपासीत, तन्मः महान् भवति, महान् भवति, तन्मह इत्युपासीत महान् भवति। तो तत् सर्वं जगतां मातरं एनां महालक्ष्मीं अनाराध्य महत्ता न भवति। एतत्तु वैष्णवं धाम यतो न वर्तते यतिः, एषा सा परमा निष्ठा सांख्यानां विदितात्मनां, एषा सा योगिनां निष्ठा यत्र गत्वा न शोचति, एषा पाशुपती निष्ठा सैषा वेदविदां गतिः, पञ्चरात्रस्य कृत्स्नस्य सैषा निष्ठा सनातनी, सैषा नारायणी देवी स्थिता नारायणात्मना, पृथक्भूता अपृथक्भूता ज्योत्स्ने महिमदीधितेः, तैश्चैर्ज्ञानैः पृथक्भूतैः आगमैश्च पृथक्विधैः, एकैवैषा परा देवी बहुधा समुपास्यते, तामुपेहि महाभागां शरणं पद्मसंभवाम्। शरणां पद्मसंभवाम्। पद्मसंभवां। तो इत्थं भूता महालक्ष्मीं समुपास्व तस्या एव शरणं गच्छ। एकान्तभावमापन्नं, कथं शरणं गच्छ? एकान्तभावमापन्नम् अव्याजां भक्तिसंस्थितं तं वीक्ष्य जगतां माता। अग्रे आगतवान्। तामुपैहि महाभाग शरणं पद्मसंभवं तपो विशेषैः विविधैस्तैस्तैश्च नियमैः शुभैः आराध्य महिषीं विष्णोः स्थिरीकुरु निजश्रियम्। लक्ष्मी आराध्य लक्ष्मी स्थिरी भवति। हाँ, ये भगवत्या अनाराध्य महत्कुतः यः लक्ष्मी महालक्ष्मीं नाराधते तस्य यो न पूजयते नित्यं चण्डिकां भक्तवत्सलां दिवाकर महाभाग। यो न पूजयते नित्यं चण्डिकां भक्तवत्सलां भस्मीकृत्यास्य पुण्यानि निर्दहेत् परमेश्वर। तस्याः विषादेन तत्प्रसादेन सर्वं नश्यति। यथा इन्द्रस्य लक्ष्मी नष्टा, तस्याः एव प्रसादेन त्वं स्वं पदं प्रापयिष्यति। स्वं पदे आराध्य महिषीं विष्णोः स्थिरीकुरु निजश्रियं। स्वस्य स्थिरीकुरु। स्वर्गलक्ष्मी भवति, भूलक्ष्मी स्वरलक्ष्मी। तत्र यन्न दुःखेन संभिन्नं न च ग्रस्तमनन्तरम् इत्यादिवत् स्वर्गलोके यादृशी लक्ष्मी भवति, श्री भवति, सा स्थैर्यं प्राप्स्यति। एषा प्रसादसुमुखी स्वं पदं प्रापयिष्यति। अभीप्सितार्थदा देवी कामिनामपि कामदा। तो अत्र केवलं तत्र देव्याः मूलप्रकृतिरूपत्वात् केवलं तत्र स्वर्गादि
प्रापकत्वं लोकेतर गमकत्वमेव भगवत्या नास्ति कामिनामपि कामदम्। ये सकामबुद्ध्याः आराधते तेषामपि तत्तत् कामनां पूरयति। लक्ष्मी उपनिषद सौभाग्य लक्ष्मी उपनिषदि तु सर्वत्र निष्कामानामेव श्रीविद्या सिद्धिः, सकामा न तु सकामानां। किन्तु ये तादृशाः न सन्ति, निर्विण्णाः न सन्ति, ये ऐहिकं गोः हिरण्यादि कामुकाः तेषामपि कामनां पूरयति। नारद उवाच इति संबोधितः शक्रो गुरुणा स्वयं आराधयितुः गुरुणा स्वयं बृहस्पतिना आराधयितु कामस्तां क्षीरोदस्योत्तरं ययौ। तत्र देव्यं तपस्तेपे बिल्वमूलनिकेतनः एकपादस्थितो मौनी काष्ठभूतो निलाशनः ऊर्ध्वदिग्बाहुवक्त्रश्च नियतो नियतात्मवान् दिव्यं वर्षसहस्रं वै तपस्तेपे सुदुश्चरम् तपसोवभृते तस्य सा देवी पद्मसंभवा प्रसन्नवदना विष्णोर्महिषी दर्शनं ददौ। तपसोवभृते तपसः अवभृत स्नानादिकम् अभिषेकः भवति। तदनन्तरं सा पद्मसंभवा पद्मोपरि स्थिता विष्णोर्महिषी तस्मै इन्द्राय दर्शनं दत्तवती। अग्रतः संस्थितां देवीं जगतां मातरं परां तां शक्रश्चक्षुषा वीक्ष्य विस्मयं परमं ययौ। विह्वलप्रणिपत्याथ पञ्जरिर्बलसूदनः श्रियं सूक्तेन तुष्टाव पद्मिनीं पाकशासनः। बल नाम कश्चित् असुरः आसीत्, राक्षसः। तस्य निग्रहेण शक्र इन्द्र एव बलसूदनः चक्षुषा भगवतीं जगतां मातरं पुरतः संप्राप्य स्वचक्षुषा वीक्ष्य स महान् विस्मितो अभूत्। विफलः जातः भक्त्यातिरेकेण प्रणिपत्य साष्टांग दंडवत् प्रणिपतितः और प्रांजलि बद्धांजलिः श्रियं सूक्तेन तुष्टाव। श्रियं भगवतीं सूक्तेन हिरण्यवर्णां हरिणीम् इत्यादि भगवतीं पद्मिनीं पाकशासनः इंद्रपर्याय इंद्रस्य अपरपर्याय। एकान्तभावमापन्नम् अव्याजं भक्तिमास्थितं तं वीक्ष्य जगतां माता वाक्यमेतदुवाचः। शक्र लक्ष्मी श्री उवाच वत्स शक्र प्रसन्नास्मि तपसा तपसूव्रत परं वृणु महाभाग किमिष्टं करवाणि ते। शक्रः अद्य मे तपसो देवी यमस्य नियमस्य च सद्य फलमवाप्तं यद्दृष्ट्वा भगवद्दृष्टा भगवती मया यदि वापि वरो देयस्त्वया मे परमेश्वरी तत्त्वं कथय देवेशी यासि त्वं यत्प्रकारिका यत्प्रमाणा यदाधारा यदुपाया सनातनी यस्य त्वं तेन वा देवी सम्बन्धस्तव यद्विधः। भगवत्याः साक्षात्कारेण इंद्रस्य बुद्धिः अतीव निर्मला जाता। तत् कथयति पुरा तो मम यदा मम श्री पूर्णा प्रवर्तिनी श्री स्यात् अखंडा पूर्णा प्रवर्तिनी श्री मे स्यात् इति न याचते। केवलम् अद्य मम तपसः फलं प्राप्तं यमस्य यमनियमयोः फलं प्राप्तं और इदानीं मया यत् भगवत्या दर्शनेन सर्वं प्राप्तं यत् चण्डीपाठे भी वर्तते भगवत्या कृतं सर्वं न किञ्चित् अवशिष्यते तद्वत् यदि वापि वरो देयस्त्वया अस्माकं महेश्वरी संस्कृता तन्नो हिंसेथा परमापदा। अत्र आपदानाम् अपि इन्द्रः न याचते अपकरणं। यदि चापि यदि वापि वरो देयस्त्वया मे परमेश्वरी तत्त्वं कथय देवेशी आत्मनः तत्त्वं मां प्रति कथ्यताम्। यासि एकः यासि त्वं यत्प्रकारात् द्विः यत्प्रमाणात् त्रिः यदाधारात् चतुः यदुपाया पञ्च यस्य षट् येन वा सप्तमः सम्बन्धस्तव अष्टमः यद्विधः सम्बन्धः। तत्र अष्टविधं रहस्यम् आत्मनः अष्टविधं रहस्यं मां प्रति कथ्यताम्
यच्चान्यत् वेदितव्यं ते नानाशास्त्रोपबृंहितं हृदयश्चेश्वरि तत्सर्वम् उपसन्नोऽस्मि अधीरो। इन्द्रः भगवत्याः महालक्ष्मेः पुरतः उपसन्नः। तो आत्मनः वृत्तान्तम् आत्मनः यद्रूपा यदाधारा यत्प्रकारा इति आत्मनः वृत्तान्तं मां शिक्षताम् और तदनन्तरम् अन्यदपि यत्किमपि वेदितव्यं भवद्विषयकं तत् मां प्रति कथय इति प्रसादिता तेन वत्सेनैव पयस्विनी। यथा वत्सः पयस्विनीं गां प्रसादयति गां च तत्र कूर्दनेन यथा वत्सः गां प्रसादयति गाश्च अतीव वत्सलाः तां जिह्वादिभिः तस्य तां लिहति तद्वत् स्निग्ध्यता मनसा पदमापाकशासनमब्रवीत्। सा भगवती अतीव स्निग्धाः तस्य शक्रस्य उपरि तस्मै कथयति श्री शृणुशक्र शृणुशक्र महाभाग या ह्यहं यत्प्रकारिका तस्याहं ते मायादृक् संबंधो मम वृत्रहन्। या हि अहं यत्प्रकारिका का किं प्रकाराः मम के सम्बन्धः इत्यादि यत् अष्टविधं यत् शुक्रेण जिज्ञासितं तत्सर्वं भगवती ज्ञापयति एकैकं कृत्वा। अस्ति अस्ति निर्दुःख सीम सुखानुभवलक्षणः परमात्मा परं यस्य पदं पश्यन्ति सूरयः। कश्चित् केषाञ्चिदात्मा स्यात् तस्यान्येषां च कञ्चन तस्याप्यन्य इति तन्तु यत्रैषा व्यवतिष्ठते अध्वनामध्वनः पारं परमात्मानमोचरे अहन्नाम स्मृतो योऽर्थः स आत्मा समुदीर्यते। अनविच्छिन्न अहमर्थः अत्र मीमांसितम्। अस्ति निर्दुःख निस्सीम सुखानुभवलक्षणः परमात्मा। निर्दुःखः यत्र दुःखादीनां त्रिविधतापानां यत्र स्पर्शः नास्ति, निस्सीम यस्य अनन्तत्वात् यत्र सीमा एव नास्ति, सुखान नित्य आनन्दस्वरूप आनन्दानुभवलक्षणः परमात्मा अस्ति। परम यस्याः परम पदं सूरयः पश्यन्ति तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततं तद्विप्रासो विपन्यवो जाग्रीवान् सत्समिन्धते। तो तादृशः सूरयः, अत्र सूरयः प्रायशः विद्वांसाः एव सर्वेभ्यः भाष्यकारेभ्यः सूरयः इति पदेन विद्वांसाः स्वीकृताः। श्री वैष्णवादिग्रन्थेषु सूरयः इति येषां सूरयः भवन्ति ये येषां गुरूणां पारम्परिकाः। कश्चित् केषाञ्चिदात्मा स्यात् तथान्येषां न कश्चन तथापि अन्य इति इत्थं तु यत्रैषा व्यवतिष्ठते। अस्य हिंदी पठ्यताम्। कश्चित् केषाञ्चिदात्मा स्यात् द्वितीयस्य किन्हीं की चित आत्मा की स्थिति कुछ होती है और किन्हीं की कुछ दूसरी होती है। साधारण मनुष्यों की चिदात्मा की स्थिति भिन्न भिन्न प्रकार की होती है। परमात्मा में सदैव एक रसता होती है जो साधारण जनों में नहीं होती। इसीलिए उन्हें सच्चिदानंद, जिसके चित्त में सदैव आनंद हो, कहते हैं। आत्मा परमात्मा इसी प्रकार व्यवतिष्ठित है। अच्छा, परमात्मा व्यवतिष्ठते, परमात्मा व्यवतिष्ठते नाम समाप्नोति। स परमात्मा इति पूर्वेण अन्वयः। स आत्मा एवं सर्वत्र यत्रेषा तथा तस्यापि अन्यस्यापि कश्चित् केषाञ्चिदात्मा स्यात् तथान्येषां च कश्चन तथाप्यन्यस्य इति इत्थं तु यत्रेषा व्यवतिष्ठते। यदि लोकेऽपि आत्मा आत्मीय भवति, आत्मीयः रागातिशयितया आत्मीयाः भवन्ति, तद्वत् तस्यापि अन्यस्यापि यत् एक एव आत्मा अवतिष्ठते। सा कथम अवतिष्ठते? सा आत्मा अध्वनामध्वनः पारं परमात्मानमोचिरे। अध्वनामध्वनः पारम्, अध्वानां त्रैवर्गिकाध्वापेक्षया परमो अध्वा मोक्षः। अध्वनां त्रैवर्गिकाणां धर्मार्थ कामरूप अध्वनाम् अपेक्षया
यः अध्वनां पारः मोक्षः तस्य नाम भवति परमात्मा। अहं नाम अत्र षडध्वानां प्रसङ्गः नास्ति, तत् व्याख्याकारेण अध्व इति अस्य त्रैवर्ग एव अर्थः स्वीकृतः। अध्वनां त्रैवर्गाणाम् अध्वनः पारं मोक्षः तस्य परं पारं परमात्मा। परमात्मनः एकः अभिधानं मोक्षः अपि वर्तते, मोक्षात्मने नमः। परमात्मा से यम अपुण्यपुण्यं परमे यम पुनर्भव निर्भराः निर्भयाः शान्ताः सन्यासिनो यान्ति तस्मै मोक्षात्मने नमः। अर्थात परमात्मा मोक्षः अपि वर्तते। मोक्षः नाम अध्वनः पारम्। तो अहम नाम स्मृतो योऽर्थः स आत्मा समुदीर्यते। एवं यः अहम् इति स्फुरणया सर्वेषां प्राणिनां हृदये अहम् इति स्फुरणात्मकः भवति। उतैनं गोपा अदृशन् उदाहर्यः सदृष्टो मृडयातिनः। उतैनं गोपादृशन् अदाहार्यः अहं नास्मि इति न कस्यापि प्रत्ययः। सर्वोऽपि जनाः अहम् अस्मि इत्येव प्रतीयते। उदाहार्यः वा सन्तु उतैनं गोपाः गोपालकाः शास्त्र शब्द संस्कारादिशून्याः ते सर्वे अहम् अस्मि इति सर्वेषाम् एव प्रत्ययः भवति। तो अहम नाम स्मृतो योऽर्थः बृहदारण्यकेऽपि अहम नाम अभूत्। तर्हि सर्व अमुकोऽहम् इति अहम पूर्वकम् एव आत्मानं ज्ञापयति, आत्मानं परिचाययति। सोऽर्थः स आत्मा समुदीर्यते अनवच्छिन्न रूपोऽहं परमात्मा इति शब्दते। अनवच्छिन्न देशकाल वस्तु परिच्छिन्न शून्यः स एव अहंकारः यः भवति तस्य शुद्ध अहंतायाः अभिधानं भवति परमात्मा। क्रोडीकृतमिदं सर्वं चेतनात्मकं येन सोऽहं स्मृतो भावः परमात्मा सनातनः स वासुदेवो भगवान् क्षेत्रज्ञः परमो मतः विष्णुर्नारायणो विश्वरूप इतीर्यते अहंतया समाक्रान्तं तस्य विश्वमिदं जगत्। आत्मा परमात्मा सच परमात्मा कीर्दसः यः अहम स्मृतो भावः अर्थात सर्वेषां स्वात्मा भेदेन ये सर्वो जनाः निसर्गतः एव जानाति अहम स्फुरणात्मकः सर्वप्राणिनां हृदये स पुनः कीदृशः स विष्णुः स नारायणः स एव विश्वरूपः स अहंतया समाक्रान्तं तस्य विश्वमिदं जगत्। सम्पूर्णं विश्वं तस्य अहंतया समाक्रान्तं पूर्णाहंतात्मकं विश्वाहंतात्मकः स भवति। वस्तु अवस्तु च तन्नास्ति यन्नाक्रान्तं अहंतया इदंतया यदा लीढम् अक्रान्तं तदहंतया। तो वस्तु वा स्यात् अवस्तुः वा स्यात्। अवस्तु नाम ये शशविषाणादयः गगनकुसुमादयः वस्तु पाषाणादीनि। तो वस्तुः वा स्यात् अवस्तुः वा स्यात् तत् अहंतया अनाक्रान्तः नास्ति। सर्वम् अहंतायाः पूर्णाहंतायाः पूर्विकया एव विषयेन्द्रिय सन्निकर्षजन्या प्रतीतिर्भवति। कथं वस्तुर्वा स्यात् अवस्तुः वा स्यात् तत् किमपि ईदृशं नास्ति यत् अहंतया पूर्णाहंतया समाक्रान्तः नास्ति। इदंतया यदा लीढम् अक्रान्तं तदहंतया। यत्किमपि इदमांशः इदंकारास्पदत्वं भवति भूतभौतिकं प्रपञ्चं स्थूल कारणात्मकं प्रपञ्चं। तो यत्किमपि इदंकारास्पदत्वेन यत्किमपि प्रतीयते तत्तर्ह्येव प्रतीयते यतो हि तस्य प्रत्यायकः तस्य प्रमाता कश्चित् आत्मा भवति। अहंता पूर्णाहंता भवति। इदंतायाः प्रतियोगित्वेन अहंता भवति। अहंतायाः प्रतियोगी इदंता भवति। यत्किमपि इदंतया आलीढम् आक्रान्तं तत् अहंतया आक्रान्तम्। चिति इत्यनेन चैत्यजातम् आक्रान्तम्। नो चेत् चैत्यस्य सिद्धिर एक अजड़ प्रमात्र सिद्धि ही शैवागमेषु वर्तते। तो कः
विदधीत कः तस्य यदि चैतन्ये सति एव जडस्य सिद्धिर्भवति। तो चैतन्य रूप अहंतया यत्किमपि आक्रांतं तद इदंतया अपि आलीढम्। तो स अहंता पूर्णाहंता रूप विश्वात्मा परमात्मा कीदृशः सर्वतः शांत वासो निर्विकारः सनातनः अनंतो देशकालादि परिच्छेद विवर्जितः। आदि इत्यनेन वस्तु इत्यस्य ग्रहणम्। इति आनन्त्यं त्रिविधं मतम्। देशतः अनन्त्यं, कालतः अनन्त्यं और वस्तुतः अनन्त्यं। देश परिच्छेद, काल परिच्छेद, वस्तु परिच्छेदात् अतीतः यः अनन्तः स भवति पूर्णाहंता रूप निर्विकारः सनातनः परमात्मा। महाविभूतिरित्युक्तो व्याप्तिः सा महती यतः तद्ब्रह्म परमं धाम निरालम्बन भावनं निस्तरङ्गामृताम्बोधिकल्पं षाड्गुण्यमुज्ज्वलम् एकन्तचिद्घनं शान्तम् उदयास्तमयोज्झितम्। शान्तम् उदयः अस्तम् उज्झितं न भवति यस्य तादृशः चिद्घनं चैतन्यात्मकम् आसमन्तात् चैत्यद्घनः घनाकारः निस्तरङ्गः अमृताम्भोधिकल्प। अमृताम्बोधौ यदि तत्र चिदञ्चन्द्रिकायाः मङ्गलाचरणे वर्तते पूर्णाम्भौ निस्तरङ्गः निस्तरङ्गः अमृताम्भोधि सदृशं षाड्गुण्यम् उज्ज्वलम्। अत्र षाड्गुण्यम् इति हिन्द्यां व्याख्या किं कृतं? षाड्गुण्य का ज्ञान शक्ति बल वीर्य तेज और ऐश्वर्य षट् गुणों से युक्त और आत्मा दीप्यमान है। हरिबुद्धि संहितायाः षाड्गुण्यम् अत्र अभिप्रेतम्। ज्ञान ऐश्वर्य बल वीर्य तेज और ऐश्वर्य षाड्गुण्यम् उज्ज्वलम्। एकं तच्चिदघनं शान्तम् उदयास्तमयोज्जितम् अपरतभूतशक्तित्वात् ब्रह्माद्वैतं तदुच्यते। तस्या परमा शक्तिर्ज्योत्स्नैव हिमदीधितेः सर्वावस्थागता देवी स्वात्मभूतानपायिनी अहंता ब्रह्मणस्तस्य साहमस्मि सनातनी आत्मा स सर्वभूतानाम् अहं भूतो हरिस्मृतः अहंता सर्वभूतानाम् अहमस्मि सनातनी। अहम नाम भगवती शक्ति महालक्ष्मी स्वात्मानं ज्ञापयति। सर्वभूतांतरात्मा भगवान हरि और तस्य अहंता इदंतायाः प्रतियोगित्वेन या इदंतायाः इदंकारास्पदं यत् चैत्यजातं भवति तं समाक्रमति सा अहम नाम अहम महालक्ष्मी। येन भावेन भवति वासुदेवः सनातन भवः अस्य देवस्य सभावो अहम् इति रीतः। येन भावेन भगवतः सनातनस्य भगवतः भवतः येन भावेन भवति तस्य भावः अहम् इति ईरितः। इदानीं भावात्मकं ब्रह्म तत्तत् शाश्वतं पदं भवन्नारायणो देवो भावोऽहं भावो लक्ष्मीरहं परम्। तो 15 अध्याय पर्यन्तम् अहमर्थः अत्र व्याख्यातम्। अग्रे श्वः विचारयिष्यामः। ओम पद्मानने पद्मिनि पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले तत्पादपद्मं मयि सन्निधत्स्व। नारायण श्रीचरणः श्वः सार्धषड्वादनतः पारायणं वर्तते।